मादृशामपकृतौ चिरदीक्षितानाम् आहनाय देवि दयतो यदसौ मुकुन्दः तन्निचितं नियमितस्तव मौलिधाम्ना तन्त्री निनादमधुरैश्च गिरां निगुप्तैः शोणादरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाहनिवशे अपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावा गोदापि देवि कमितुर्न सुनर्मदासि वल्मीकतः श्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कवि सार्वभौमः घोदे किमद्भुतमिदं यदमीश्वदन्ते वक्त्रारविन्दमकरन्दनिभः प्रबन्धः भोक्तुं तव प्रियतमं भवतेव गोदे भक्तिं निजां प्रणयभावनया गृणन्तः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयत्ति हृदयं गुरुवस्त्वदीयः